श्री कात्यायनी अष्टकम् अवर्षिसंज्ञम् पुरमस्ति लोके कात्यायनी तत्र विराजते या प्रसाददाया प्रतिभातदीया सा छत्रपुर्यां जयती हगेया। त्वमस्य भिन्नैव विभासि तस्य तेजस्विनीदीपजदीपकल्पा कात्यायनी स्वाश्रितदुक्कहत्री, पवित्रगात्रीमतिमानदात्री ब्रह्मोरुवेतालकसिंहदाडो सुभैरवैरग्निगणाभिधेन संसेव्यमाना गणपत्यभिख्या युजा च देवी स्वगणैरिहासी गोत्रेषु जातैर्जमदग्निभारद्वाजात्रिसत्काश्यपकौशिकानाम् कौण्डिन्यवत्सान्वयजैश्च विप्रैर्निजैर्निषेव्ये वरदे नमस्ते भजामि गोक्षीरकृताभिषेके रक्ताम्बरे रक्तसुचन्दनाङ्क्ते त्वाम्बिल्वपत्रीशुभदामशोभे भक्षप्रिये हृत्प्रियदीपमाले खड्गं च शङ्खं महिषासुरीयं पुच्छं त्रिशूलं महिषासुरास्ये प्रवेशितं देविकरैर्दधाने रक्षा निशं मां महिषासुरघ्ने स्वाग्रस्तभाणेश्वरनामलिङ्गं सुरत्नकं रुक्ममयं किरीट्मा शीर्षे दधाने जय हे शरण्ये विद्युत्प्रभे मां जयिनं कुरोष्व नेत्रावती विद्याधरैर्नाग गणैश्च सेव्ये दयाघने प्रापयशं मातर्यशोधे शुभदे शुभाक्षी इदं कात्यायनी देव्याः प्रसादाष्टकमिष्टदम् कुमठाचार्यजं भक्त्या पठेद्यः स सुखी भवेत् इति श्रीकावत्यायनी अष्टकं सम्पूर्णम्